नमस्कारः। मम नाम प्राची अमोल कासारे। अहं षड्कक्षा पाठयन्ति। मम विद्यालये नाम स्वामी विवेकानंद पब्लिक स्कूल घाटनांदूर। मम विद्यालये नगरस्य मध्ये स्थितः अस्ति। अत्र अनेक छात्राः पठन्ति। विद्यालये अनेक शिक्षकाः विषयान् पाठयन्ति। उद्यानं विविधाः वृक्षाः सन्ति। वृक्षेषु पक्षिणां कलकूजनं कर्णप्रियं भवति। एक विशालः सभागारः अस्ति। सभागारः मनोहरः अस्ति। सभागारे छात्राः एकाग्र प्रार्थना कुर्वन्ति। विषये बुद्धिविकासः भवति। शारीरिकविकासः क्रीडनेन भवति। प्रतिदिनं योगस्य कक्षा भवति। विद्यालयस्य वातावरणम् अतीव मनोहरः भवति। धन्यवादः।